मन्य अभिमातिमस्मे रुजन् मृणन् प्रामृणन् प्रेहियत्रान् उग्रन्ते पाय नन्वाररध्रे वशी वशं नयस एकयत्वम् एको बहो नामसि मन्यवेळित विषं विषयुधये संशेषाधे अकृत्तरुक्त्वया युजा वयं द्युमन्तं घोषं विजयाय कृण्महे विजेशकृदिन्द्राय वानवब्रवो अस्माकं मन्य अधिपाभावेह प्रियन्ते नाम सहरे गृणेमसि विद्मातमुत्संयुता बभूथा आभत्या सहजा वज्रसायकसः बिभर्षभिभूत उत्तारम् कृत्वा न मन्य सह मेद्येधि महाधनस्य पुरोहत संसृजे संदृष्टं धनामुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्यः धियं दधाना हृदयेषु यत्रावः पराजितासो अपञ्जायन्तां अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप्छन्दः विश्वरूपे श्रीमहाविष्णुदेवता श्रीमहाविष्णुप्रसादसिद्ध्यर्थे पारायणे विनियोगः। भूतकृद्भूतभृद्भाव भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभो शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनस्तुष्टास्थविष्ठस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णालोहिताक्षः प्रदर्दनः प्रभूतस्त्रितगुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भोगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वे मेधावे विक्रमः क्रमः अनुत्तमो दुराधर्ष्यः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिस्तृतः सर्वसमनः सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रविश्वयो निश्चुतिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विष्पक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्तुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्योहश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयो निःपुनर्वसः उपेन्द्रो वामनः प्रांशुरमोघः शिजुरोद्दितः अदेन्द्रः सङ्ग्रहः सर्गो धतात्मा नियमो यमः वेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः
महाबुद्धिर्महावीर्य महाशक्तिर्महाद्युतिः अमेयात्मा महादृढक महेश्वास महेभर्ता श्रीनिवासः सदां गतिः अनिरुद्धः सदानन्द गोविन्द गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यः सर्वदृक्सिंहः सन्धाता सन्ध्यमान् स्थिरः अजो धर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषस्त्रग्वे वाचस्पतिरुदारधेः अग्रणीर्ग्रामणे श्रीमान् न्यायनेता समेरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अहः संवर्तको वह्निर्निलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभग्विभुः सत्कर्ता सत्कदिः साधर्जह्नर्नारायणो नरः असंख्येय प्रमेयात्मा विशिष्टः शिष्टकृच्छुजिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसः नैकरूपो बृहद्रूपः शुभिविष्टः प्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्द्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुश्शुचबिन्दुस्तुरेश्वरः औषधं जगदस्येतः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनोऽनिलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवायुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धैर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजदेवः पुरन्दरः अशोकस्तारुणस्तारः शूरः शौर्यर्जुनेश्वरः अनुकूलश्चतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अथवस्रभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोहितो मार्गो हेतर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशमः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भवः व्यवसायो व्यवस्थानः संस्थानस्थानदोद्भवः परद्भिर्पर्वस्पष्टस्पष्टः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदाः प्रणवः प्रतः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्टो भोर्धर्मयोपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहमः
यज्ञयुज्यो महेज्यश्चक्रदस्तत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमत्तमम् सुरदस्सुमजस्सूक्ष्मस्सुख च स्वकदस्फुरद मनोहरयुतक्रोध वीरबाहुर्विदारणः स्वापनस्त्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मगुब्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशरविधाता कृतलक्षणः गभस्तिनेमिस्सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेव महादेव देवेश देवभृद्गरः उत्तरागापतिरगाप्ता ज्ञानगम्यः पुरातनः शरीरी भूतभृद्भोक्ता कपीन्द्र भूरिदक्षिणः सोमपामृतपः सोमः पुरुजित्पुरुषत्तमः विनियोज्यः सत्यसन्धोदाशार्हः सात्वताम्पतिः जीवा विनयिता साक्षी मुकुन्दमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अयो महार्हस्वाभाव्यो युतामित्रः प्रमाधिमः आनन्दानन्दनानन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्थितशाध्यक्षो महाहृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्घर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दे वनमारे हरायुधः आदित्यो ज्योतिरादित्यस्य विष्णुर्गतिसत्तमः खण्डपरशर्दारुणो द्रविडप्रदः दिवस्पृक् सर्वद्रव्यासो वाजस्पतिरयोनिजः त्रिसामासामगः सामनिर्वाणम् भेषजम् भिषक सन्न्यासकृच्छमश्शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तितः स्रष्टा कुमुदः कुवदेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमगच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीजः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दगन्धर्जदर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वदश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भोजर्विशोकशोकनाशनः अर्चुष्मादर्च्युतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नामितविक्रमः कालनेमिनिहा वीरः शौरिः शूरनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरानन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महारगः महागदर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसप्रदः वसप्रदो वासुदेव वसर्वसमनाहविः सद्गजः सत्कजः सत्ता सद्भोजस्तत्परायणः शूरसेनो यदश्रेष्ठः सन्निवादस्यामनः भूतावासो वासुदेवः सर्वासु निलयो निलः दत्पः दत्पदो दृप्तो दुर्धरोद्धापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमा
अनेकमूर्तिरव्यक्तश्रुतमूर्तिश्रुतानुमः एकोनैकस्तवः कक्यं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घटाशीर्जलश्चलः अमानी मानुदो मान्यो लोकस्वामीति लोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदितिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुदन्तस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा गतकर्मा गतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को राजसनः शृङ्गे जयन्तः सर्वविद्यये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतमवः सर्वज्ञः सर्वतोमुखः सुलभः सौव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदम्बरोऽश्वत्थश्चाणोरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तविधाः सप्तवाहनः अमूर्तिरनघो चिन्त्योभयकृद्भयनाशमः अनिर्बृहत्कृतस्थूलो गुणभरं निर्गुणामः अधृतः स्वधृतः स्वास्थ्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी यः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितातमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिस्तुरतिर्हृतभग्विभो अनन्तहृतभग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षे लोकाधिष्ठानमद्भुतः समात्सनातनतमः कपिलः कपिरव्ययः रौद्रः कुण्डले चक्रे विक्रम्योर्जितशासनः शब्दादिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो